वन्दित, सुन्दरि माधवि चन्द्रसोदरि हे ममये ये मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलवासिनि वेदनुते पङ्कजवासिनि देवसोपूजित सद्गुणवाषणि शान्तयुते जय जय हे कामिनी आदिलक्ष्मी सदा पालय मा कामिनी वैदिकरूपिणि वेदमये शिरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणश्रुतपादयुते जय जय हे मधुसूदनकामिनि दानलक्ष्मि सदा पालय मा जयवरवर्षिणि वैष्णविभार्गवि मन्त्रस्वरूपिणि मन्त्रमये शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचिनि साधुजनशिता पादयुते जय जय मधुसूदमनकामिनि धैर्यलक्ष्मी सदा पालय मा धैर्यलक्ष्मि सदा पालय मा जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगचतुरगपदातिसमावृत परिजनमण्डितलोकनुते हरिहरब्रह्मसुपूजितसेविततापनिवारिणि पदयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय मा गजलक्ष्मीरूपेण पालय मा अयिकगवायिनि मोहिनि चक्रिणि राघविवदिनि ज्ञानमये गुणगणवारिदिलोकहितैषिणि सप्त स्वरवरगननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मी पालय मा ಸಂತನಲಕ್ಷ್ಮೀ ಪಾಲಯ ಜಯ ಕಮಲಾ ಸದ್ಗತಿ ದಾ ಜ್ಞಾನ ಗಾನಮಯಿ ಅನುದಿಮರ್ಜಿತ ಸರ ಉಸಿತ ವಾಸಿತ ವೈಭವ ವಂದಿತ ಶಂಕರ ದೇಶಿಕ ಮಾನ್ಯಪತೆ जय जय हे मधुसूदनकामिनि विद्यालक्ष्मी सदा पालय मा सुरेश्वरी भारती भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतः हस्य मुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदास्तयुते जय जय हे मधुसूदनकामिनिमिनिमिनि विद्यालक्ष्मि सदा पालय मा दिमि दिमि दिन्दिमि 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 दुन्दुविनादसम्पूर्णमये गम गम गङ्गम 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 शङ्कनिनाद वेदपुराणितिहासुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय धनलक्ष्मीरूपेण पालय